श्रीगणेशाय नमः। अथ श्री नवनाग स्तोत्रम्। अगस्त्यश्च पुलस्त्यश्च वैशम्पायन एव च सुमन्तु जैमिनिश्चैव पञ्चैते वज्रवारकाः। मुनेः कल्याणमित्रस्य जैमिनेश्चापि कीर्तनात् विद्युदग्निभयं नास्ति लिखितं गृहमण्डले। अनन्तो वासुकिः पद्मो महापद्मश्च तक्षकः कुलीरः कर्कटः शङ्खश्चाष्टौ नागाः प्रकीर्तिताः। यत्रा हि साई भगवान् यत्रास्ते हरिरीश्वरः। भङ्गो भवति वज्रस्य तत्र शूलस्य का कथा। ब्रह्मलोकेषु ये सर्पाः शेषनागपुरोगमाः। नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। इन्द्रलोकेषु ये सर्पाः वासुकी प्रमुखादयः। नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। कद्रवेयाश्च ये सर्पाः मातृभक्तिपरायणा। नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। इन्द्रलोकेषु ये सर्पाः तक्षका प्रमुखादयाः। नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। सत्यलोकेषु ये सर्पाः वासुकिना च रक्षिता। नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। मलये चैव ये सर्पाः कर्कोटकप्रमुखादयः। नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। पृथिव्यां चैव ये सर्पाः ये साकेतवासिना। नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। सर्वग्रामेषु ये सर्पाः वसन्ति सुसंस्थिता। नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। ग्रामे वा यदि वारण्ये ये सर्पा प्रचरन्ति च। नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। समुद्रतीरे ये सर्पा जलवासिनः। नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। रसातलेषु या सर्पाः अनन्तादिमहाबलाः। नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। अथ श्री नागस्तोत्रम्। ब्रह्मलोके च ये सर्पाः शेषनागाः पुरोगमाः। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रुद्रलोके च ये सर्पाः तक्षकः प्रमुखास्तथा। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। खाण्डवस्य तथा दाहे स्वर्गं च ये च समाश्रिताः। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। सर्पसत्रे च ये सर्पाः अस्थिकेनाभिरक्षिताः। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। प्रलये चैव ये सर्पाः कार्कोटप्रमुखाश्च ये। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ये सर्पाः पर्वतेषु धारिसन्धिषु संस्थिताः। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ग्रामे वा यदि वारण्ये ये सर्पाः प्रचरन्ति च। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। पृथिव्यां चैव ये सर्पाः बिलसंस्थिताः। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रसातले च ये सर्पाः अनन्तादिमहाबलाः। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। अगस्त्यश्च पुलस्त्यश्च वैशम्पायन एव च। सुमन्तु जैमिनिश्चैव पञ्चैते वज्रवारकाः। मुनेः कल्याणमित्रस्य जैमिनिश्चापि कीर्तनात्। विद्युदग्निभयं नास्ति लिखितं गृहमण्डले। अनन्तो वासुकिः पद्मो महापद्मश्च तक्षकः। कुलीरः कर्कटः शङ्खश्चाष्टौ नागाः प्रकीर्तिताः। यत्रा हि साई भगवान् यत्रास्ते हरिरीश्वरः। भङ्गो भवति वज्रस्य तत्र शूलस्य का कथा। ब्रह्मलोकेषु ये सर्पाः शेषनागपुरोगमाः। नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। इन्द्रलोकेषु ये सर्पाः वासुकी प्रमुखादयः। नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। कद्रवेयाश्च ये सर्पाः मातृभक्तिपरायणा। नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। इन्द्रलोकेषु ये सर्पाः तक्षका प्रमुखादयाः। नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। सत्यलोकेषु ये सर्पाः वासुकिना च रक्षिता। नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। मलये चैव ये सर्पाः कर्कोटकप्रमुखादयः। नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। पृथिव्यां चैव ये सर्पाः ये साकेतवासिना। नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। सर्वग्रामेषु ये सर्पाः वसन्तिषु संस्थिता। नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। ग्रामे वा यदि वारण्ये ये सर्पा प्रचरन्ति च। नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। समुद्रतीरे ये सर्पा जलवासिनः। नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। रसातलेषु या सर्पाः अनन्तादिमहाबलाः। नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। अथ श्री नागस्तोत्र। ब्रह्मलोके च ये सर्पाः शेषनागाः पुरोगमाः। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रुद्रलोके च ये सर्पाः तक्षकः प्रमुखास्तथा। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। खाण्डवस्य तथा दाहे स्वर्गं च ये च समाश्रिताः। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। सर्पसत्रे च ये सर्पाः अस्थिकेनाभिरक्षिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। प्रलये चैव ये सर्पाः कार्कोटप्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ये सर्पाः पर्वतेषु धारिसन्धिषु संस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ग्रामे वा यदि वारण्ये ये सर्पाः प्रचरन्ति च नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। पृथिव्यां चैव ये सर्पाः बिलसंस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रसातले च ये सर्पाः अनन्तादिमहाबलाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। अगस्त्यश्च पुलस्त्यश्च वैशम्पायन एव च सुमन्तु जैमिनिश्चैव पञ्चैते वज्रवारकाः। मुनेः कल्याणमित्रस्य जैमिनेश्चापि कीर्तनात् विद्युदग्निभयं नास्ति लिखितं गृहमण्डले। अनन्तो वासुकिः पद्मो महापद्मश्च तक्षकः कुलीरः कर्कटः शङ्खश्चाष्टौ नागाः प्रकीर्तिताः। यत्रा हि साई भगवान् यत्रास्ते हरिरीश्वरः भङ्गो भवति वज्रस्य तत्र शूलस्य का कथा। ब्रह्मलोकेषु ये सर्पाः शेषनागपुरोगमाः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। इन्द्रलोकेषु ये सर्पाः वासुकी प्रमुखादयः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। कद्रवेयाश्च ये सर्पाः मातृभक्तिपरायणा नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। इन्द्रलोकेषु ये सर्पाः तक्षका प्रमुखादयाः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। सत्यलोकेषु ये सर्पाः वासुकिना च रक्षिता नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। मलये चैव ये सर्पाः कर्कोटकप्रमुखादयः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। पृथिव्यां चैव ये सर्पाः ये साकेतवासिना नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। सर्वग्रामेषु ये सर्पाः वसन्तिषु संस्थिता नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। ग्रामे वा यदि वारण्ये ये सर्पा प्रचरन्ति च नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। समुद्रतीरे ये सर्पा जलवासिनः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। रसातलेषु या सर्पाः अनन्तादिमहाबलाः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। अथ श्री नागस्तोत्रम्। ब्रह्मलोके च ये सर्पाः शेषनागाः पुरोगमाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रुद्रलोके च ये सर्पाः तक्षकः प्रमुखास्तथा नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। खाण्डवस्य तथा दाहे स्वर्गं च ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। सर्पसत्रे च ये सर्पाः अस्थिकेनाभिरक्षिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। प्रलये चैव ये सर्पाः कार्कोटप्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ये सर्पाः पर्वतेषु धारिसन्धिषु संस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ग्रामे वा यदि वारण्ये ये सर्पाः प्रचरन्ति च नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। पृथिव्यां चैव ये सर्पाः बिलसंस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रसातले च ये सर्पाः अनन्तादिमहाबलाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। अगस्त्यश्च पुलस्त्यश्च वैशम्पायन एव च सुमन्तु जैमिनिश्चैव पञ्चैते वज्रवारकाः। मुनेः कल्याणमित्रस्य जैमिनेश्चापि कीर्तनात् विद्युदग्निभयं नास्ति लिखितं गृहमण्डले। अनन्तो वासुकिः पद्मो महापद्मश्च तक्षकः कुलीरः कर्कटः शङ्खश्चाष्टौ नागाः प्रकीर्तिताः। यत्रा हि साई भगवान् यत्रास्ते हरिरीश्वरः भङ्गो भवति वज्रस्य तत्र शूलस्य का कथा। ब्रह्मलोकेषु ये सर्पाः शेषनागपुरोगमाः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। इन्द्रलोकेषु ये सर्पाः वासुकी प्रमुखादयः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। कद्रवेयाश्च ये सर्पाः मातृभक्तिपरायणा नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। इन्द्रलोकेषु ये सर्पाः तक्षका प्रमुखादयाः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। सत्यलोकेषु ये सर्पाः वासुकिना च रक्षिता नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। मलये चैव ये सर्पाः कर्कोटकप्रमुखादयः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। पृथिव्यां चैव ये सर्पाः ये साकेतवासिना नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। सर्वग्रामेषु ये सर्पाः वसन्तिषु संस्थिता नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। ग्रामे वा यदि वारण्ये ये सर्पा प्रचरन्ति च नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। समुद्रतीरे ये सर्पा ये सर्पा जलवासिनः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। रसातलेषु या सर्पाः अनन्तादिमहाबलाः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। अथ श्री नागस्तोत्रम्। ब्रह्मलोके च ये सर्पाः शेषनागाः पुरोगमाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रुद्रलोके च ये सर्पाः तक्षकः प्रमुखास्तथा नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। खाण्डवस्य तथा दाहे स्वर्गं च ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। सर्पसत्रे च ये सर्पाः अस्थिकेनाभिरक्षिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। प्रलये चैव ये सर्पाः कार्कोटप्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ये सर्पाः पर्वतेषु धारिसन्धिषु संस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ग्रामे वा यदि वारण्ये ये सर्पाः प्रचरन्ति च नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। पृथिव्यां चैव ये सर्पाः बिलसंस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रसातले च ये सर्पाः अनन्तादिमहाबलाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। अगस्त्यश्च पुलस्त्यश्च वैशम्पायन एव च सुमन्तु जैमिनिश्चैव पञ्चैते वज्रवारकाः। मुनेः कल्याणमित्रस्य जैमिनेश्चापि कीर्तनात् विद्युदग्निभयं नास्ति लिखितं गृहमण्डले। अनन्तो वासुकिः पद्मो महापद्मश्च तक्षकः कुलीरः कर्कटः शङ्खश्चाष्टौ नागाः प्रकीर्तिताः। यत्रा हि साई भगवान् यत्रास्ते हरिरीश्वरः भङ्गो भवति वज्रस्य तत्र शूलस्य का कथा। ब्रह्मलोकेषु ये सर्पाः शेषनागपुरोगमाः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। इन्द्रलोकेषु ये सर्पाः वासुकी प्रमुखादयः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। कद्रवेयाश्च ये सर्पाः मातृभक्तिपरायणा नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। इन्द्रलोकेषु ये सर्पाः तक्षका प्रमुखादयाः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। सत्यलोकेषु ये सर्पाः वासुकिना च रक्षिता नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। मलये चैव ये सर्पाः कर्कोटकप्रमुखादयः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। पृथिव्यां चैव ये सर्पाः ये साकेतवासिना नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। सर्वग्रामेषु ये सर्पाः वसन्ति सुसंस्थिता नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। ग्रामे वा यदि वारण्ये ये सर्पा प्रचरन्ति च नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। समुद्रतीरे ये सर्पा जलवासिनः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। रसातलेषु या सर्पाः अनन्तादिमहाबलाः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। अथ श्री नागस्तोत्रम्। ब्रह्मलोके च ये सर्पाः शेषनागाः पुरोगमाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रुद्रलोके च ये सर्पाः तक्षकः प्रमुखास्तथा नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। खाण्डवस्य तथा दाहे स्वर्गं च ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। सर्पसत्रे च ये सर्पाः अस्थिकेनाभिरक्षिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। प्रलये चैव ये सर्पाः कार्कोटप्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ये सर्पाः पर्वतेषु धारिसन्धिषु संस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ग्रामे वा यदि वारण्ये ये सर्पाः प्रचरन्ति च नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। पृथिव्यां चैव ये सर्पाः बिलसंस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रसातले च ये सर्पाः अनन्तादिमहाबलाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। अगस्त्यश्च पुलस्त्यश्च वैशम्पायन एव च सुमन्तु जैमिनिश्चैव पञ्चैते वज्रवारकाः। मुनेः कल्याणमित्रस्य जैमिनेश्चापि कीर्तनात् विद्युदग्निभयं नास्ति लिखितं गृहमण्डले। अनन्तो वासुकिः पद्मो महापद्मश्च तक्षकः कुलीरः कर्कटः शङ्खश्चाष्टौ नागाः प्रकीर्तिताः। यत्रा हि साई भगवान् यत्रास्ते हरिरीश्वरः भङ्गो भवति वज्रस्य तत्र शूलस्य का कथा। ब्रह्मलोकेषु ये सर्पाः शेषनागपुरोगमाः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। इन्द्रलोकेषु ये सर्पाः वासुकी प्रमुखादयः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। कद्रवेयाश्च ये सर्पाः मातृभक्तिपरायणा नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। इन्द्रलोकेषु ये सर्पाः तक्षका प्रमुखादयाः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। सत्यलोकेषु ये सर्पाः वासुकिना च रक्षिता नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। मलये चैव ये सर्पाः कर्कोटकप्रमुखादयः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। पृथिव्यां चैव ये सर्पाः ये साकेतवासिना नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। सर्वग्रामेषु ये सर्पाः वसन्ति सुसंस्थिता नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। ग्रामे वा यदि वारण्ये ये सर्पा प्रचरन्ति च नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। समुद्रतीरे ये सर्पा जलवासिनः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। रसातलेषु या सर्पाः अनन्तादिमहाबलाः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। अथ श्री नागस्तोत्रम्। ब्रह्मलोके च ये सर्पाः शेषनागाः पुरोगमाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रुद्रलोके च ये सर्पाः तक्षकः प्रमुखास्तथा नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। खाण्डवस्य तथा दाहे स्वर्गं च ये च समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। सर्पसत्रे च ये सर्पाः अस्थिकेनाभिरक्षिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। प्रलये चैव ये सर्पाः कार्कोटप्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ये सर्पाः पर्वतेषु धारिसन्धिषु संस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ग्रामे वा यदि वारण्ये ये सर्पाः प्रचरन्ति च नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। पृथिव्यां चैव ये सर्पाः बिलसंस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रसातले च ये सर्पाः अनन्तादिमहाबलाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। अगस्त्यश्च पुलस्त्यश्च वैशम्पायन एव च सुमन्तु जैमिनिश्चैव पञ्चैते वज्रवारकाः। मुनेः कल्याणमित्रस्य जैमिनेश्चापि कीर्तनात् विद्युदग्निभयं नास्ति लिखितं गृहमण्डले। अनन्तो वासुकिः पद्मो महापद्मश्च तक्षकः कुलीरः कर्कटः शङ्खश्चाष्टौ नागाः प्रकीर्तिताः। यत्रा हि साई भगवान् यत्रास्ते हरिरीश्वरः भङ्गो भवति वज्रस्य तत्र शूलस्य का कथा। ब्रह्मलोकेषु ये सर्पाः शेषनागपुरोगमाः। नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। इन्द्रलोकेषु ये सर्पाः वासुकी प्रमुखादयः। नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। कद्रवेयाश्च ये सर्पाः मातृभक्तिपरायणा। नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। इन्द्रलोकेषु ये सर्पाः तक्षका प्रमुखादयाः। नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। सत्यलोकेषु ये सर्पाः वासुकिना च रक्षिता। नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। मलये चैव ये सर्पाः कर्कोटकप्रमुखादयः। नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। पृथिव्यां चैव ये सर्पाः ये साकेतवासिना। नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। सर्वग्रामेषु ये सर्पाः वसन्ति सुसंस्थिता। नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। ग्रामे वा यदि वारण्ये ये सर्पा प्रचरन्ति च। नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। समुद्रतीरे ये सर्पा जलवासिनः। नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। रसातलेषु या सर्पाः अनन्तादिमहाबलाः। नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। अथ श्री नागस्तोत्र। ब्रह्मलोके च ये सर्पाः शेषनागाः पुरोगमाः। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रुद्रलोके च ये सर्पाः तक्षकः प्रमुखास्तथा। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। खाण्डवस्य तथा दाहे स्वर्गं च ये च समाश्रिताः। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। सर्पसत्रे च ये सर्पाः अस्थिकेनाभिरक्षिताः। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। प्रलये चैव ये सर्पाः कार्कोटप्रमुखाश्च ये। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ये सर्पाः पर्वतेषु धारिसन्धिषु संस्थिताः। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ग्रामे वा यदि वारण्ये ये सर्पाः प्रचरन्ति च। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। पृथिव्यां चैव ये सर्पाः बिलसंस्थिताः। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रसातले च ये सर्पाः अनन्तादिमहाबलाः। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। अगस्त्यश्च पुलस्त्यश्च वैशम्पायन एव च। सुमन्तु जैमिनिश्चैव पञ्चैते वज्रवारकाः। मुनेः कल्याणमित्रस्य जैमिनेश्चापि कीर्तनात् विद्युदग्निभयं नास्ति लिखितं गृहमण्डले। अनन्तो वासुकिः पद्मो महापद्मश्च तक्षकः कुलीरः कर्कटः शङ्खश्चाष्टौ नागाः प्रकीर्तिताः। यत्रा हि साई भगवान् यत्रास्ते हरिरीश्वरः। भङ्गो भवति वज्रस्य तत्र शूलस्य का कथा। ब्रह्मलोकेषु ये सर्पाः शेषनागपुरोगमाः। नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। इन्द्रलोकेषु ये सर्पाः वासुकी प्रमुखादयः। नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। कद्रवेयाश्च ये सर्पाः मातृभक्तिपरायणा। नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। इन्द्रलोकेषु ये सर्पाः तक्षका प्रमुखादयाः। नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। सत्यलोकेषु ये सर्पाः वासुकिना च रक्षिता। नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। मलये चैव ये सर्पाः कर्कोटकप्रमुखादयः। नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। पृथिव्यां चैव ये सर्पाः ये साकेतवासिना। नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। सर्वग्रामेषु ये सर्पाः वसन्ति सुसंस्थिता। नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। ग्रामे वा यदि वारण्ये ये सर्पा प्रचरन्ति च। नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। समुद्रतीरे ये सर्पा जलवासिनः। नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। रसातलेषु या सर्पाः अनन्तादिमहाबलाः। नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। अथ श्री नागस्तोत्र। ब्रह्मलोके च ये सर्पाः शेषनागाः पुरोगमाः। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रुद्रलोके च ये सर्पाः तक्षकः प्रमुखास्तथा। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। खाण्डवस्य तथा दाहे स्वर्गं च ये च समाश्रिताः। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। सर्पसत्रे च ये सर्पाः अस्थिकेनाभिरक्षिताः। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। प्रलये चैव ये सर्पाः कार्कोटप्रमुखाश्च ये। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ये सर्पाः पर्वतेषु धारिसन्धिषु संस्थिताः। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ग्रामे वा यदि वारण्ये ये सर्पाः प्रचरन्ति च। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। पृथिव्यां चैव ये सर्पाः बिलसंस्थिताः। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रसातले च ये सर्पाः अनन्तादिमहाबलाः। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। अगस्त्यश्च पुलस्त्यश्च वैशम्पायन एव च सुमन्तु जैमिनिश्चैव पञ्चैते वज्रवारकाः। मुनेः कल्याणमित्रस्य जैमिनेश्चापि कीर्तनात् विद्युदग्निभयं नास्ति लिखितं गृहमण्डले। अनन्तो वासुकिः पद्मो महापद्मश्च तक्षकः। कुलीरः कर्कटः शङ्खश्चाष्टौ नागाः प्रकीर्तिताः। यत्रा हि साई भगवान् यत्रास्ते हरिरीश्वरः। भङ्गो भवति वज्रस्य तत्र शूलस्य का कथा। ब्रह्मलोकेषु ये सर्पाः शेषनागपुरोगमाः। नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। इन्द्रलोकेषु ये सर्पाः वासुकी प्रमुखादयः। नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। कद्रवेयाश्च ये सर्पाः मातृभक्तिपरायणा। नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। इन्द्रलोकेषु ये सर्पाः तक्षका प्रमुखादयाः। नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। सत्यलोकेषु ये सर्पाः वासुकिना च रक्षिता। नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। मलये चैव ये सर्पाः कर्कोटकप्रमुखादयः। नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। पृथिव्यां चैव ये सर्पाः ये साकेतवासिना। नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। सर्वग्रामेषु ये सर्पाः वसन्ति सुसंस्थिता। नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। ग्रामे वा यदि वारण्ये ये सर्पा प्रचरन्ति च। नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। समुद्रतीरे ये सर्पा जलवासिनः। नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। रसातलेषु या सर्पाः अनन्तादिमहाबलाः। नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। अथ श्री नागस्तोत्र। ब्रह्मलोके च ये सर्पाः शेषनागाः पुरोगमाः। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रुद्रलोके च ये सर्पाः तक्षकः प्रमुखास्तथा। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। खाण्डवस्य तथा दाहे स्वर्गं च ये च समाश्रिताः। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। सर्पसत्रे च ये सर्पाः अस्थिकेनाभिरक्षिताः। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। प्रलये चैव ये सर्पाः कार्कोटप्रमुखाश्च ये। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ये सर्पाः पर्वतेषु धारिसन्धिषु संस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ग्रामे वा यदि वारण्ये ये सर्पाः प्रचरन्ति च नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। पृथिव्यां चैव ये सर्पाः बिलसंस्थिताः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रसातले च ये सर्पाः अनन्तादिमहाबलाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। अगस्त्यश्च पुलस्त्यश्च वैशम्पायन एव च सुमन्तु जैमिनिश्चैव पञ्चैते वज्रवारकाः। मुनेः कल्याणमित्रस्य जैमिनेश्चापि कीर्तनात् विद्युदग्निभयं नास्ति लिखितं गृहमण्डले। अनन्तो वासुकिः पद्मो महापद्मश्च तक्षकः कुलीरः कर्कटः शङ्खश्चाष्टौ नागाः प्रकीर्तिताः। यत्रा हि साई भगवान् यत्रास्ते हरिरीश्वरः भङ्गो भवति वज्रस्य तत्र शूलस्य का कथा। ब्रह्मलोकेषु ये सर्पाः शेषनागपुरोगमाः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। इन्द्रलोकेषु ये सर्पाः वासुकी प्रमुखादयः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। कद्रवेयाश्च ये सर्पाः मातृभक्तिपरायणा नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। इन्द्रलोकेषु ये सर्पाः तक्षका प्रमुखादयाः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। सत्यलोकेषु ये सर्पाः वासुकिना च रक्षिता नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। मलये चैव ये सर्पाः कर्कोटकप्रमुखादयः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। पृथिव्यां चैव ये सर्पाः ये साकेतवासिना नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। सर्वग्रामेषु ये सर्पाः वसन्ति सुसंस्थिता नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। ग्रामे वा यदि वारण्ये ये सर्पा प्रचरन्ति च नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। समुद्रतीरे ये सर्पा जलवासिनः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। रसातलेषु या सर्पाः अनन्तादिमहाबलाः नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। अथ श्री नागस्तोत्र। ब्रह्मलोके च ये सर्पाः शेषनागाः पुरोगमाः नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रुद्रलोके च ये सर्पाः तक्षकः प्रमुखास्तथा नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। खाण्डवस्य तथा दाहे स्वर्गं च ये च समाश्रिताः। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। सर्पसत्रे च ये सर्पाः अस्थिकेनाभिरक्षिताः। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। प्रलये चैव ये सर्पाः कार्कोटप्रमुखाश्च ये। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ये सर्पाः पर्वतेषु धारिसन्धिषु संस्थिताः। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ग्रामे वा यदि वारण्ये ये सर्पाः प्रचरन्ति च। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। पृथिव्यां चैव ये सर्पाः बिलसंस्थिताः। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रसातले च ये सर्पाः अनन्तादिमहाबलाः। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। अगस्त्यश्च पुलस्त्यश्च वैशम्पायन एव च सुमन्तु जैमिनिश्चैव पञ्चैते वज्रवारकाः। मुनेः कल्याणमित्रस्य जैमिनेश्चापि कीर्तनात् विद्युदग्निभयं नास्ति लिखितं गृहमण्डले। अनन्तो वासुकिः पद्मो महापद्मश्च तक्षकः। कुलीरः कर्कटः शङ्खश्चाष्टौ नागाः प्रकीर्तिताः। यत्रा हि साई भगवान् यत्रास्ते हरिरीश्वरः। भङ्गो भवति वज्रस्य तत्र शूलस्य का कथा। ब्रह्मलोकेषु ये सर्पाः शेषनागपुरोगमाः। नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। इन्द्रलोकेषु ये सर्पाः वासुकी प्रमुखादयः। नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। कद्रवेयाश्च ये सर्पाः मातृभक्तिपरायणा। नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। इन्द्रलोकेषु ये सर्पाः तक्षका प्रमुखादयाः। नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। सत्यलोकेषु ये सर्पाः वासुकिना च रक्षिता। नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। मलये चैव ये सर्पाः कर्कोटकप्रमुखादयः। नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। पृथिव्यां चैव ये सर्पाः ये साकेतवासिना। नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। सर्वग्रामेषु ये सर्पाः वसन्तिषु संस्थिता। नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। ग्रामे वा यदि वारण्ये ये सर्पा प्रचरन्ति च। नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। समुद्रतीरे ये सर्पा जलवासिनः। नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। रसातलेषु या सर्पाः अनन्तादिमहाबलाः। नमोऽस्तु तेभ्यः सर्पेभ्यः सुप्रीताः मम सर्वदा। अथ श्री नागस्तोत्रम्। ब्रह्मलोके च ये सर्पाः शेषनागाः पुरोगमाः। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। विष्णुलोके च ये सर्पाः वासुकी प्रमुखाश्च ये। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रुद्रलोके च ये सर्पाः तक्षकः प्रमुखास्तथा। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। खाण्डवस्य तथा दाहे स्वर्गं च ये च समाश्रिताः। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। सर्पसत्रे च ये सर्पाः अस्थिकेनाभिरक्षिताः। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। प्रलये चैव ये सर्पाः कार्कोटप्रमुखाश्च ये। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। धर्मलोके च ये सर्पाः वैतरण्यां समाश्रिताः। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ये सर्पाः पर्वतेषु धारिसन्धिषु संस्थिताः। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। ग्रामे वा यदि वारण्ये ये सर्पाः प्रचरन्ति च। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। पृथिव्यां चैव ये सर्पाः बिलसंस्थिताः। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। रसातले च ये सर्पाः अनन्तादिमहाबलाः। नमोऽस्तु तेभ्यः सुप्रीताः प्रसन्नाः सन्तु मे सदा। श्री नवनागदेवार्पणमस्तु।